विषये भवरोगिणा विषये सर्वविद्यानां दक्षिणामूर्तये नमः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीगुरुभ्यो नमः हरिः ओम् नोरीरिषोमापराधाः येन सपत्ना अपदे भवन्तः क्षिप्यामवबाधामहेताम् असवो रुद्रा आदित्यादुपरिस्पृशं मोक्षरञ्चेन्द्रारमलिराजमग्रह्णम् सर्वाञ्चमिन्द्रमनुतो हवामहे योगो जिद्धनजिदश्वजित्यः इमं नो यज्ञं यरवे तस्मास्य कुर्मो हरिवो वीतिनन्त्वा देवीं वाचमजनयन्त देवान्तां विश्वरूपाः असवो वदन्ति तानो मन्त्रे समूर्धन्तु मानाधेदर्वागत्मानपदुष्युतैतो अयं मुहूर्तः सुमुहूर्तोऽस्तु एतत् सुमुहूर्तकाले सूर्यादिनवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु या फलनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मञ्चन्वदोहसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनम् तस्मात् शिवं मे स्यादतशान्तिं प्रयच्छ मे फलदानकल्पोक्तसम्पूर्णसकलफलावाप्तिरस्तु सप्रथसभां मे गोपाय एकसभ्या आसभासतः तानन्द्रियावतद्गुरु सर्वमायुरुपासता सभायै नमः अपवित्रः पवित्रो वा सर्वावस्तु अपवित्रः पवित्रो वा सर्वावस्थानगोऽपि स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरश्रुतिः पुण्डरीकाक्षाय नमः आचम्या केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ गोविन्दाय नमः विष्णुवे नमः मधुसूदनाय नमः कृष्णाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरब्धाय नमः पुरुषोत्तमाय नमः सुरक्षकाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः आदो दीपं प्रज्वाल्य ओम श्रीप्यस्वजातवेदो पद्मान्यदुर्गमः अशोकृष्टमध्यमः जीवनं सतिशो दिशा आर्द्रं वदति ज्योतिरहमस्मि ज्योतिर्वदति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुहोमि स्वाहा ज्योतिरधिष्ठानदेवताभ्यः इति प्रज्वल्या अलङ्कृत्य प्रज्वल्यालङ्कृत्या ध्यान आवाहनादि यावच्छक्ति षोडशोपचार पूजार्थं पुष्पं समर्पयामि दीपं ज्योति परं ब्रह्म दीपं ज्योति जनार्दन दीपेन वर्धते ज्ञानं दीपः सर्वतमोपहः ज्योतिरधिष्ठानदेवताभ्यः प्रार्थना नमस्कारं समर्पयामि शिवो नाम रूपाभ्यां यादेवी सर्वमङ्गला विजयोत्सवस्मरणात्मं सां सर्वतो जयमङ्गलं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव क्रियाबलं दैवबलं तदेव लक्ष्मीपते केन्द्रियतो स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनकरः तत्र श्रीर्विजयो भूतिर्ध्रुवाणि धर्मतिर्मनानि सर्वे सकलकल्याणभाग्यस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके
शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शशिपुरन्दराभ्यां नमः अरुन्धति वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो नमो नमः अयं मुहूर्तः सुमुहूर्तो अस्तु उत्तिष्ठन्तभूतपिशाचाः एते भूतभारकाः एतेषां विरोधेन ब्रह्मकर्म समारभे प्राणानायम्या अंगुल्याग्रे नासिकाग्रे संपीड्यं पापनाशनं प्राणायाम विधं प्रोक्तं ऋषिभिः परिकल्पितं विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुः सर्वेषां भक्तजनानां उपात्तदर्दक्षयद्वारा परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते श्री महाविष्णुराज्ञेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यदेशे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ स्मर्तमानव्यवहारिकचान्द्रमानेन श्री शोभकृत्नाम संवत्सरे दक्षिणायने हिमवन्तर्दो मार्गशीर्षमासे शुक्लपक्षे पौर्णमास्यां वासरः भौमवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थो श्रीमान् गोत्रः भारद्वाजस गोत्रः श्रीपाद दुर्गा श्रीनिवास नामधेयः धर्मपत्नी समेतः अहमन्कोण श्रीमतः गोत्रस्य भारद्वाजस गोत्रस्य श्रीपाद श्रीनिवास दुर्गा श्रीपाद दुर्गा श्रीनिवास नामधेयस्य धर्मपत्नी समेतस्य धर्मपत्न्याः भान अमृतलक्ष्मी नामधेयायाः दम्पत्योः आयुष्याभिवृद्ध्यर्थं दम्पत्योः कुमार्याः भारद्वाजसगोत्रायाः कनिष्का श्रीदत्तनामधेयायाः कनिष्ठकुमार्याः भारद्वाजसगोत्रवत्याः ललितीशा श्रीदत्तनामधेयायाः सहकुटुम्बानाम् आयुष् लोक कल्याणार्थम वीरवेंकट सत्यनारायण देवता पूर्वक श्रीपादवल्लभ नृसिंह सरस्वती महासरस्वती स्वरूप श्री दत्तात्रेय देवता आलय निर्माण अंगभूत अद्य दिवसे आलये प्रतिष्ठापित उत्सवमूर्ति दत्तात्रेय देवता अनुग्रह संपूर्ण कृपाकटाक्ष सर्व भक्तजनस्य सिद्ध्यर्थम अद्य दिवसे संकल्पित अशेष सिद्धमंगल स्तोत्र पारायण पूर्वक सुगंध द्रव्योदकेन महा विशेष दत्तात्रेय अभिषेचन आख्यम शुभकर्म करिष्यमाणः आदौ निर्विघ्न परिसम अवाप्ति अर्थम श्री महागणपति पूजां अहम करिष्ये। మనస్ఫూర్తిగా దత్తాత్రేయ స్వామి వారికి నమస్కారం చేసుకుని ఈరోజు దత్తజయంతి సందర్భంగా మీరు సంకల్పించినటువంటి యొక్క కార్యం ఏదైతే ఉందో ఈ కార్యంలో ఎటువంటి ఆటంకాలు విఘ్నాలు లేకుండా పరిపూర్ణంగా దిగ్విజయంగా యొక్క కార్యక్రమం జరిగేటట్టుగా అనుగ్రహించమని గణపతిని ప్రార్థించి చేతిలో నీళ్ళు పోసుకుని వదిలిపెట్టారు. తదంగ కలశారాధనం కరిష్యే కలశే గంధపుష్పాక్షతైరభ్యర్చ్య कलशस्य मुखे विष्णुः कंठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षोतु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बु समाश्रिताः आकलशे एषु धावति पवित्रे परिशिच्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदगो सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आपोन्नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दाकुस्यापो ज्योतिगुष्यापो गुष्याप सत्यमाप सर्वा देवता आपो भूर्भुवस्सुवराप ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु
आयान्तु श्री महागणपति पूजार्थं दुरदक्षजकारकाः कलशोदकेन देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य पूजाद्रव्याणि सम्प्रोक्ष्य ओं गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनं महागणपतिं साङ्गं सायुधं सवाहनं सशक्तिपत्नी पुत्रपरिवार समेतं महागणपतिमावाहयामि स्थापयामि पूजयामि असुनीते पुनरस्मासु चक्षुः प्राणमिहनो देहि भोगं ज्योक्पश्येम सूर्यमुच्चरन्तमनमते मृळयानस्वस्ते अमृतं वै प्राणा अमृतमापः प्राणानेव यथा स्थानमपह्वयते महागणाधिपतये नमः प्राणप्रतिष्ठापनमुहूर्तः सुमुहूर्तो अस्तु महागणाधिपतये नमः स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ओं ध्यानं मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं न ते तरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजं मचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा महागणाधिपतये नमः ध्यायामि महागणाधिपतिम् आवाहयामि महागणाधिपतये नमः नवरत्नखचितहेमसिंहासनार्धमक्षतान् समर्पयामि महागणाधिपतये नमः पादयोः पाद्योः समर्पयामि महागणाधिपतये नमः हस्तयोरर्घ्यं समर्पयामि महागणाधिपतये नमः मुखे आचमनो समर्पयामि आपोहिष्ठामयो भुवस्तानपूर्जे तथातना महेरणाय चक्षसे यो वश्यपतमोरसस्तस्य भाजयते हनः उषतीर्व मातरः तस्मा अरङ्गमामपो यस्य क्षजाय जन्मथा आपो जनयथा जनः महागणाधिपतये नमः शुद्धोदकस्नानो समर्पयामि स्नानानन्तरो शुद्ध आचमनीयं समर्पयामि अभिवस्त्रासुवसनान्यऋषाभिधेनो सुदुषाः पूयमानाः अभिचन्द्राभर्तवेनो हिरण्याभ्यश्वान् रथिनो देवसोमा महागणाधिपतये नमः वस्त्रार्धमक्षतान् समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तादो आयुष्यमग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः महागणाधिपतये नमः यज्ञोपवीतार्धमक्षतान् समर्पयामि गन्धद्वारान्दुराधर्षा नित्यपुष्टाङ्करेशनीं ईश्वरीको सर्वभूतानां तामिहोपक्वये श्रियं महागणाधिपतये नमः दिव्यपरिमलचन्दनं समर्पयामि आयनेते परायने दूर्वा आरोहन्तु पुष्पिणीः रदाश्च पुण्डरीकान् समुद्रस्य गृहाय मे महागणाधिपतये नमः अलङ्करणार्थम् अक्षतान् समर्पयामि पुष्पैः पूजयामि ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णकाय नमः ओं लंबोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं गणाधिपाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं भालचन्द्राय नमः ओं गजाननाय नमः ओं वक्रतुण्डाय नमः ओं शूर्पकर्णाय नमः ओं हेरम्बाय नमः ओं स्कन्दपूर्वजाय नमः ओं सर्वसिद्धिप्रदायकाय नमः ओं कुमारगुरवे नमः श्री महागणाधिपतये नमः नानाविध परिमल पत्रपुष्पाक्षतपूजा समर्पयामि धूपं वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्
महागणाधिपतये नमः परिमलधूपमाघ्रापयामि साज्यं विवर्तसंयुक्तं वह्निना योजितं प्रियं गृहाण मङ्गलं दीपं त्रैलोक्यनिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाघोरा दिव्यज्योतिर्नमोऽस्तु ते महागणाधिपतये नमः साक्षात् दीपं दर्शयामि धूपदीपानन्तरो शुद्ध आचमनीयं समर्पयामि नैवेद्यम् ओं भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि महागणाधिपतये नमः अवसरार्धं नारिकेलशकलं निवेदयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं यानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा मध्ये मध्ये पानीयो समर्पयामि अमृताभिधानमसि उत्तरापुरुषणो समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयो समर्पयामि भूगे फले सकर्पूरैर्नागवल्ले तलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां महागणाधिपतये नमः ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि मङ्गलनीराजनम् ओं सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य जामुखे तयामास गोसृजामसि महागणाधिपतये नमः आनन्दकर्पूरदिव्यमङ्गलनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि गजानन भगवानुकी जय सुमुखश्चेकदन्तश्च कपिलोकदकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशीतारनामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् महागणाधिपतये नमः वेदोक्तदिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सलानि यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिपा महागणाधिपतये नमः भावनया प्रदक्षिण नमस्कारं समर्पयामि छत्रमाच्छादयामि चामराभ्यां वीदयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि आन्दोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि समस्त राजोपचार देवोपचार भक्त्योपचार सर्वोपचार पूजां समर्पयामि यस्य स्मृत्या च नामोक्त्य तव पूजा क्रियादिशो न्यूनं सम्पूर्णता यात सद्यो वन्दे गणाधिपं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत् पूजितं मया देव परिपूर्णं तदस्तु ते अनया ध्यानावाहनाद यावच्छक्ति षोडशोपचार पूजया च भगवान् सर्वात्मकः महागणपतिः सुप्रीतः सुप्रसन्नो वरदो भवतु उत्तरे शुभकर्मणि अविघ्नम् अस्तु इति भवन्तः ब्रुवन्तु उत्तरे शुभकर्मण्या विघ्नमस्तु सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगो हरतु मे पापं दूर्वादु स्वप्रणाशने महागणपति प्रसाद सिद्धिरस्तु यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः गणपतिं यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च।